ॐ यां मेधां देवगणाः पितरश्चोपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु। अयि भोः मान्याः, भवन्तः सर्वेपि वीडियो अपि स्विच् आफ् कुर्वन्तु इति निवेदयामि। आदौ मदीयं परिचयं संक्षेपेण प्रस्तौमि। वीडियो आफ् कुर्वन्तु। रमादेवी वर्य। मदीयः परिचयः। अहमस्मि वरलक्ष्मीः। संस्कृतपरिषदि सहाचार्या अस्मि। अद्यतनं मम व्याख्यानं संस्कृत कॉम्पिटिशनल लिंग्विस्टिक्स संस्कृत संगणक भाषाशास्त्रम्। अस्मिन् विषये अत्र संस्कृत संगणक भाषाशास्त्रम् इति शीर्षकम् आश्रित्य व्याख्यानं करोमि खलु। भाषाशास्त्रम् अथवा लिंग्विस्टिक्स इत्युक्ते किम्? भाषायाः अध्ययनं। कीदृशम् अध्ययनं? वैज्ञानिकम् अध्ययनं। तत्र के अंशाः भवितुमर्हन्ति इत्युक्ते वाक्यविश्लेषणं, पदविश्लेषणम्, अर्थविश्लेषणम्, अनन्तरं वर्णोच्चारणं, सन्दर्भानुकूलार्थविचारः इत्यादयः विषयाः अन्तर्भवन्ति। अधुना संगणक भाषाविज्ञानं, संस्कृत संगणक भाषाविज्ञानं। तो संस्कृत भाषाविज्ञानम् अवगम्यते। संस्कृत संगणक भाषाविज्ञानं तन्नाम संगणकशास्त्र दिशा संस्कृतभाषायाः वैज्ञानिकं विश्लेषणम्। एतदेकम् अन्तःशास्त्रम् अस्ति। मल्टीडिसिप्लिनरी रिसर्च फील्ड अस्ति। अनुसन्धानं क्षेत्रम्। 20 वर्षेभ्यः पूर्वम् आविर्भूतं नूतनं किञ्चन अनुसन्धानक्षेत्रम्। अस्मिन् त्रीणि क्षेत्राणि भवन्ति, त्रयः विषयाः भवन्ति। एकम् इन्फर्मेशन् टेक्नालजी, अपरं पाणिनीयं व्याकरणं, तृतीयमस्ति भाषाशास्त्रम्। मनुष्यः जननादारभ्य मरणपर्यन्तं विभिन्नव्यापारान् सम्पादयति। तत्र भाषया एव व्यापारान् सम्पादयति इति अस्माकम् अनुभवगोचरः विषयः। भाषायां चतुर्विधकौशलानि भवन्ति इति वयं जानीमः। श्रवणं, सम्भाषणं, पठनं, लेखनम् इति। एतैः कौशलैः अस्माकं मस्तिष्कं प्रवृद्धं भवति। भाषाकौशलम् अधिगच्छति, विश्लेषयति, पदं विश्लेषयति, वाक्यं विश्लेषयति, अर्थं विश्लेषयति, अनन्तरं वर्णोच्चारणम् इत्यादिकम् अधिगच्छति, वर्णोच्चारणविधानम् अधिगच्छति। वाग्व्यापारान् करोति। अधुना वयं धिया एतत् सर्वमपि सम्पादयामः। यदा सङ्गणकयन्त्रं, सङ्गणकशास्त्रं, कंप्यूटर सैन्स् आविष्कृतं तदा कृतकधीः इति किञ्चन पदम् अतीव लोकप्राचुर्यं प्राप्तम्।
आर्टिफिशियल् इण्टेलिजेन्स् कृतकधीः इति। किमर्थं कृतकधीः? वयं बहूनां यन्त्राणाम् उपयोगं कुर्मः। प्राचीनकाले मनुष्यः भिन्नभिन्न यन्त्राणाम् आविष्कारं कृत्वा जीवनं सुकरं कृतवान्। आधुनिककाले वाहनानि, सङ्गणकयन्त्राणि, दूरभाषायन्त्राणि, भिन्नभिन्न वस्त्रक्षालनार्थं यन्त्राणि, पाकोपकरणानि, एतानि सर्वाणि अपि जीवनं सुकरं कुर्वन्ति। समकाले बहूनि कार्याणि साधयितुं शक्नोति मनुष्यः। तथैव अत्यल्पे जीवने अत्यधिकं कार्यं कार्यजातं सम्पादनीयम्। अपि च बहुभाषाः अध्येतव्याः, बहुसाहित्यम् अधिगन्तव्यम् इति चिन्तयति मनुष्यः। इदानीं संस्कृतम् अस्ति किञ्चन तस् यत्र बहु प्राचीनं साहित्यम् अस्ति। तत्र वैदिकसाहित्यं, लौकिकसाहित्यम् अस्ति। केचन बाल्यादारभ्य संस्कृतम् अधीयते, केचन मनुष्यजीवनस्य चतस्रः दशाः सन्ति इति वयं जानीमः। ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यासाश्रमः इति। केचन ब्रह्मचर्याश्रमात् आरभ्य संस्कृतम् अधीयते, केचन तु वानप्रस्थाश्रमात् अधीयते। तस्मिन् वानप्रस्थाश्रमे ये अध्येतारः संस्कृतस्य अध्ययनं कर्तुमिच्छन्ति तदा क्लेशम् अनुभवन्ति। यतोहि तदा मस्तिष्के किञ्चित् शैथिल्यं जायते, क्षीणतां गच्छति, शरीरेऽपि धातुक्षयः भवति, मस्तिष्कमपि तावत् तीव्रमतिः न भवति, मनुष्यः तीव्रमतिः न भवति। तर्हि तस्य किञ्चित् कृतकधीः अपेक्षते। कृतकधिया अध्ययनं सुकरं भवेत्। तया वयं भाषायाः कौशलम् अध्ययनं च कर्तुं शक्नुमः। एतत् प्रयोजनं मनसि निधाय अध्येतॄणाम् उपकाराय एतत् शास्त्रम् आविर्भूतम्, अन्तःशास्त्रम्, संस्कृत कॉम्पिटिशनल लिंग्विस्टिक्स, संस्कृत संगणक भाषा शास्त्रम्। कथम् एतत् प्रवर्तते इति वयम् आदौ पश्यामः। स्क्रीन् शेरिङ्ग् न भवति, एकवारं पश्यतु। एतत् कथम् अपनेतव्यम्? अस्तु। इतः पूर्वमेव अहम् उक्तवती भाषाशास्त्रं नाम भाषायाः अध्ययनं, पदार्थविश्लेषणं, पदविश्लेषणं, पदार्थविश्लेषणं, वाक्यविश्लेषणं, वाक्यार्थविश्लेषणं, वर्णोच्चारणम् इत्यादिकं सर्वमपि भाषाशास्त्रे अन्तर्भवन्ति। तर्हि वयं ये ज्येष्ठाः सन्ति, संस्कृतभाषायाः अध्ययनस्य आरम्भं कुर्वन्ति, तेषां कथम् एतद् यान्त्रिकविश्लेषणं यन्त्रं सहकरोति। तर्हि तत्र वयं यथा रामः वनं गच्छति इति पदं श्रुत्वा
विश्लेषयामः तथा यन्त्रस्य साहाय्येन वयं कर्तुं शक्नुमः वा? श्रवणगोचरं यदा जायते तदा मस्तिष्कं किं करोति? वाक्यं किं, वाक्यगतपदानि कानि, आम्, पदविश्लेषणं किं? रामः, पुल्लिङ्गम्, एकवचनं, प्रथमा विभक्तिः इति विश्लेषयति। पुनः द्वितीयं पदं वनं, वनं नपुंसकलिङ्गम्, अनन्तरं द्वितीया विभक्तिः, इतोपि किम् अस्ति? एकवचनं, ततोपि अधिकम् अकारान्तः इति। अन्यत् किं? गच्छति, अत्र क्रियापदम् इति। क्रियापदस्य विश्लेषणं कथं करोति? वर्तमानकालः, एकवचनं, प्रथमपुरुषः इत्यादिकम्। एवं पदविश्लेषणं कृत्वा पदार्थविचारमपि कृत्वा वाक्यार्थविश्लेषणं करोति। तथैव वयं कानिचन साधनानि अपि उपयुञ्ज्महे, उपयोक्तुं शक्नुमः। तादृशं निर्माणमपि अधुना कृतमस्ति। पदविश्लेषिका, यथा वयं रामः वनं गच्छति इत्यस्य वाक्यस्य वाक्यगतपदानां विश्लेषणं कुर्मः, तथा यन्त्रेण कथं कर्तुं शक्नुमः इति। इतः पूर्वं रामः वनं गच्छति इति वयं दृष्टवन्तः, तथैव अत्र यन्त्रे सहायेन वयं तस्य पदस्य विश्लेषणं कुर्मः। रामः इति पदस्य प्रदानेन यन्त्रं वयं प्रवर्तयामः चेत् रामः इति पदस्य विश्लेषणं यन्त्रं करोति। कृपया प्रतीक्ष्यताम् इति अत्र यन्त्रं प्रतीक्षां करोतु इति अस्मान् सूचयति। वयं प्रतीक्षां कुर्मः। अत्र चतुर्विध चत्वारः विभागाः सन्ति। एकम् इन्पुट् एन्कोडिङ्ग् इति अस्ति, द्वितीयम् औट्पुट् एन्कोडिङ्ग्, तृतीयमस्ति अत्र यस्य पदस्य विश्लेषणं वयं कर्तुम् इच्छामः तस्य पदस्य उट्टङ्कनं कुर्मः। अनन्तरं चतुर्थमस्ति सब्मिट् इति, यन्त्राय समर्पयतु इति वदति। तर्हि अत्र देवनागरी इन्पुट् एन्कोडिङ्ग् कया लिप्या वयं दातुं शक्नुमः। देवनागरी, अस्माकं देशे देवनागर्याः उपयोगः भवति। यस्मिन् देशे देवनागर्याः उपयोगः न प्रचलति तत्र WX आल्फाबेटिक् नोटेशन् वयम् उपयोक्तुं शक्नुमः। लोके विभिन्न नोटेशन्स् उपयोगः भवति। WX आल्फाबेटिक्, ITRANS 503, वेल् 2S, SLP1, क्योटो, हार्वर्ड्, IAST, रोमन् डायक्रिटिक् इति। एतदेव एकं शास्त्रमपि अस्ति एन्कोडिङ्ग् इति। पुनः औट्पुट् एन्कोडिङ्ग् केवलं देवनागरी, IAST, रोमन् डायक्रिटिक्स् इति द्विविधमेव अस्ति। इदानीं यान्त्रिकपदविश्लेषणं पश्यामः चेत् अस्माभिः प्रदत्तं पदमस्ति रामः। तर्हि अत्र विश्लेषणं द्विविधमस्ति इति द्रष्टुं शक्नुमः। कथम्? एकं पाटलवर्णेन प्रदर्श्यते, अपरं नीलवर्णेन प्रदर्श्यते। किमस्ति नीलवर्णेन प्रदर्शितं? राम, पुम्, अनन्तरम् एकं, पुनः एक इति अस्ति। तर्हि अस्य संक्षेपपदावल्याः अर्थः कः इत्युक्ते, रामशब्दः, वयं रामः इति पदस्य विश्लेषणं कुर्मः तर्हि राम इति बेस् वर्ड् प्रातिपदिकमस्ति। जेण्डर्, लिङ्गं किं? पुंलिङ्गम्। एकम् इति एतत् संख्या किं सूचयति इत्युक्ते
प्रथमा विभक्तिः इति। पुनः अपरं पदम् एक इति अस्ति, तद् एकवचनं वचनं सूचयति। हा, इदानीं पाटलवर्णेन यद् विश्लेषणमस्ति तत् किम्? मानवमस्तिष्कं तु एकं विश्लेषणं जानाति। रामशब्दः पुल्लिङ्गः, अकारान्तः पुल्लिङ्गः, प्रथमाविभक्ति एकवचनं। किन्तु इदानीम् अपरं विश्लेषणं किम् अस्माकं मस्तिष्कम् एतत् जानाति वा? केचन वैयाकरणाः जानीयुः, सामान्यजनाः एतद्विश्लेषणं न जानीयुः। किम् एतद्विश्लेषणम् इत्युक्ते रा इति अस्ति, कर्तरि, लट्, वु, बहु, परस्मैपदी, अदादिः। व्याकरणछात्राः एतद्विश्लेषणम् अवगन्तुं शक्नुवन्ति। सामान्याः नूतनाः ये अधुनैव भाषाध्ययनक्षेत्रं प्रविष्टवन्तः ते किञ्चित् अवगच्छन्ति। यदा शिक्षकः बोधयति तदा अवगन्तुं शक्नुवन्ति। अत्र रा इति धातुः। धातुः इत्युक्ते क्रियापदस्य मूलपदं, मूलम् अस्ति। धातुः इति उच्यते। क्रियापदस्य यद् मूलम् अस्ति तस्य व्यवहारः धातुः इति क्रियते। कर्तरि, अत्र वयं संस्कृतभाषायां प्रयोगं त्रिधा प्रयोगं प्राप्नुमः। एकं कर्तरि प्रयोगः, द्वितीयं कर्मणि प्रयोगः, तृतीयः भावे प्रयोगः। आङ्ग्लभाषायां वाಯ್स् इति उच्यते। प्रयोगः नाम वाಯ್स्। कर्तरि प्रयोगः, कर्मणि प्रयोगः, एक्टिव् वाಯ್स्, पैसिव् वाಯ್स्। अत्र रामः इति कर्तरि प्रयोगे एक्टिव् वाಯ್स् अस्ति इति वदति। लट् वर्तमान, भूतवर्तमान भविष्यकालाः सन्ति। अत्र लट् इत्युक्ते तद् वर्तमानकालं सूचयति। उ इति अक्षरमस्ति, तद् उत्तमपुरुषः इति। लट् उत्तमपुरुषः इति बहुवचनं। उत्तमपुरुषः नाम आङ्ग्लभाषायां फस्ट् पर्सन्, सेकेण्ड् पर्सन्, थर्ड् पर्सन् इति वदामः। उत्तमपुरुषः थर्ड् पर्सन् इति अर्थं सूचयति। बहु इति अस्ति, बहु नाम बहुवचनं। परस्मैपदी अदादिः इति। परस्मैपदी इति धातवः इति क्रियापदानां ये मूलाः भवन्ति, धातवः खलु, ते धातवः द्विविधाः भवन्ति। द्वौ वर्गौ भवतः, धातुगणे द्वौ वर्गौ भवतः। परस्मैपदी धातवः, आत्मनेपदी धातवः इति। अनन्तरं संस्कृतभाषायां 2000 धातवः सन्ति। एते 2000 धातवः अपि 10 गणेषु विभक्ताः भवन्ति, 10 क्लासेस्। तत्र अदादिगणः इति एकः गणः। रा इति धातुः अदादिगणे अन्तर्भवति। एतत् सर्वं विश्लेषणं यन्त्रं करोति, अनन्तरं प्रदर्शयति, अस्मान् बोधयति। रामः वनं गच्छति इति पदे वयं रामः इति पदस्य विश्लेषणं यत् पुल्लिङ्ग, प्रथमा, एकवचनम्, अकारान्तम् इति कुर्मः। यतोहि अस्माकं मस्तिष्कं किञ्चित् परिणतम् अस्ति, सन्दर्भानुकूल अर्थम् एव विश्लेषयति। अतः वयम् एकमेव विश्लेषणं कुर्मः, सन्दर्भानुकूलं विश्लेषणं। यन्त्रं तु तत् सन्दर्भं नावगच्छति। अत्र एषः लोपः अस्ति। सन्दर्भानुकूलार्थं विश्लेषयितुं यन्त्रं न शक्नोति। किन्तु तत्र वैशिष्ट्यमपि अस्ति। यन्त्रस्य वैशिष्ट्यं किम् इत्युक्ते सर्वविधविश्लेषणानि प्रदर्शयति। रामः इति न केवलं नामवाचकपदम्, अपि तु क्रियापदमपि अस्ति इति। अस्तु, इतोपि विशेषणं किम् अस्ति? वैयाकरणः तु रामः इति पदस्य इतोधिकं विश्लेषणं कर्तुं शक्नोति। सामान्यजनः कर्तुं न शक्नोति। तर्हि यन्त्रस्य साहाय्येन सः सामान्यजनः एतस्य विश्लेषणस्य आधारेण इतोपि किं ज्ञातुं शक्नोति इति पश्यामः। तर्हि रामः इति अकारान्तपुल्लिङ्गशब्दस्य रूपाणि कथं भवति इति यन्त्रस्य साहाय्येन यन्त्रं बोधयति अस्मान्। तो रामः पुल्लिङ्गशब्दः खलु,
तर्हि प्रथमा विभक्ति द्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी सप्तमी सम्बोधन प्रथमा विभक्ति एवं सप्तविभक्तयः अतिरिक्तमेकं सम्बोधन प्रथमा विभक्ति भवति तेषां रूपाणि एवं भवन्ति इति यन्त्रं शब्दरूपाणि अपि प्रदर्शयति वयम् एकं शब्दं प्रदर्शयामः चेत् एकं पदं यन्त्राय समर्पयामः चेत् यन्त्रं पदस्य विश्लेषणं करोति पदस्य रूपाणि अपि प्रदर्शयति यदि शब्दरूपम् अस्ति तर्हि शब्दरूपाणि प्रदर्शयति वयं शब्दं शृणुमः अधुना शब्दस्य विश्लेषणं कुर्मः शब्दरूपाणि जानीमः इतः इतोधिकम् अपि अस्माकं मस्तिष्कं यदा पदं श्रवणगोचरं भवति अस्माकं मस्तिष्कमपि किं करोति एतत् सर्वं विश्लेषणं करोति पदस्य विश्लेषणं कृत्वा किं करोति पदार्थविश्लेषणमपि करोति तर्हि यन्त्रमपि पदार्थविश्लेषणं कर्तुं सहायं करोति अत्र उपरि यत् प्रातिपदिकमस्ति तस्य अ, पदं पदे एकं लिङ्क् निहितमस्ति तत्र कोशाः सन्ति के कोशाः अमरकोशः आप्टे हिंदी कोशः मोनियर् विलियम्स् संस्कृत हिंदी कोशः हेरिटेज संस्कृत फ्रेंच कोशः CCS डिक्शनरी संस्कृतं जर्मन् कोशः इति अमरकोशं पश्यामः रामस्य पर्यायवाचि शब्दाः के तत्रापि अमरकोशे भिन्नभिन्नवर्गाः भवन्ति स्वर्गवर्गः सिंहादिवर्गः धीवर्गः विशेषनिघ्नवर्गः नानार्थवर्गः तर्हि रामपदस्य पर्यायवाचिशब्दाः एतेषु वर्गेषु के सन्ति इति अत्र सम्पूर्णं विवरणं दृश्यते एकस्य अहं केवलम् अधुना एकस्य साधनस्य प्रदर्शनं करोमि एकं साधनं प्रदर्शयामि किं तद् पदविश्लेषकं मार्फोलॉजिकल एनालाइजर एतस्य एकस्य साधनस्य प्रदर्शनाय विवरणाय एव एककक्षा अपेक्षते वस्तुतः अत्र पर्यायवाचिशब्दाः प्रदर्शिताः यन्त्रेण प्रदर्शिताः रामस्य अनन्तरं भवन्तः सावकाशम् एतत् सर्वं पश्यन्तु एतावन्ति पदानि सन्ति स्वर्गवर्गे सिंहादिवर्गे अपि पश्यन्तु उदाहरणं बलभद्र हलो एतावन्ति पदानि सन्ति अत्रापि वयम् अपरमेकं वैशिष्ट्यं द्रष्टुं शक्नुमः एतेषु पदेषु वयं कर्सर् इति साधनं संस्थाप्य कुर्मः चेत् पुनः तस्य पदस्य रूपाणि दृश्यन्ते प्रातिपदिकं बेस् वर्ड् उपरि वयं कर्सर् स्थापयित्वा नदामः पुनः तस्यापि कोशगतविवरणं ज्ञातुं शक्नुमः इति विशेषः पश्यन्तु अत्र तो रामः इति प्रातिपदिकम् आश्रित्य वयं कोशान् परिशीलयामः अमरकोशं प्रदर्शितं पुनः आप्टे कोशं प्रदर्श्यते तस्य हिंदी विवरणं राम इति शब्दस्य प्रयोगः कुत्र कुत्र लभ्यते सन्दर्भानुकूलार्थः के सन्ति कति पुस्तकेषु कति ग्रन्थेषु एतस् शब्दस्य प्रयोगः अस्ति एतत् सर्वमपि विवरणम् अत्र द्रष्टुं शक्नुमः इदानीं मोनियर् विलियम्स् डिक्शनरी यदि आङ्ग्लभाषया वयम् अर्थं ज्ञातुम् इच्छामः तस्यापि अर्थः अत्र भवति हेरिटेज् अनपेक्षितं तथापि अहं प्रदर्शयामि अत्र फ्रेञ्च् भाषया अस्ति पुनः जर्मन् भाषयापि वयं द्रष्टुं शक्नुमः कोशविवरणमपि अत्र ज्ञायते अन्यः विशेषः प्रातिपदिकम् आश्रित्य कोशदर्शनं कोशगतविवरणं तस्य अध्ययनं सर्वं सम्भवति एतत् सर्वं यः परिशोधनं करोति तस्य उपयोगाय कल्पते अध्ययनार्थं उपयोक्तुं शक्नुमः अनुसन्धानार्थमपि उपयोक्तुं शक्नुमः अन्यच्च अत्र रूपाणि सन्ति सर्वमपि हैपर् टेक्स्ट् दृश्यते खलु
तो रामः एतेषां सर्वमपि अधोरेखाः सन्ति। यस्य कस्यापि रूपस्य उपरि वयं कर्सर् स्थापयामः चेत्, क्लिक् कुर्मः चेत् तत्रापि लिङ्क् अस्ति। तर्हि एतत् किम् इत्युक्ते रामशब्दस्य निष्पत्तिः कथं भवति, रूपसिद्धिः कथं भवति। प्रातिपदिकं मूलपदं तु राम इति, तर्हि रामः इति, रामौ, रामाः इति रूपाणि कथं सिद्ध्यन्ति, रूपसिद्धिः अपि अत्र दृश्यते। तद्विवरणं सम्पूर्णं प्रदर्शयति यन्त्रं, ससूत्रं प्रदर्शयति। कति सूत्राणि पदसिद्धि रूपसिद्धौ अन्तर्भवन्ति इति। प्रायः उपचत्वारिंशत् सूत्राणि अत्र दृश्यन्ते। अस्तु, एतदस्ति पदविश्लेषणं, शब्दविश्लेषणम्। इदानीं द्वितीयं विश्लेषणमस्ति, तद् क्रियापदविश्लेषणम्। अत्रापि रा इति धातुः खलु, अस्य विवरणं पश्यामः। रा इति धातुः तद् अदादिगणीयः, तस्य रूपाणि कथं भवन्ति। तत्र परस्मैपदी धातुः खलु, लट्, लिट्, लुट्, लृट्, लोट्, लङ्, विधिलिङ्, आशीर्लिङ्, लुङ्, लृङ्, एवं 10 लकाराः भवन्ति। लेट् वेदे इति एकादशः अपि लकारः अस्ति, किन्तु वेदे एव वैदिकसाहित्ये एव भवति, अतः अत्र 10 लकाराः। तो 10 लकारेषु, लकारः नाम अत्र टेन्स् इति वक्तुं शक्नुमः। पुनः वर्तमानकालेपि भूतकाले त्रिविधाः भवन्ति, भविष्यत्काले अपि भवन्ति। यथा आङ्ग्लभाषायां प्रेजेण्ट्, सिम्पल् प्रेजेण्ट्, प्रेजेण्ट् कण्टिन्यूस्, प्रेजेण्ट् पर्फेक्ट्, पर्फेक्ट् टेन्स्, प्रेजेण्ट् पर्फेक्ट् कण्टिन्यूस् टेन्स्, एवं तथा पास्ट् टेन्स् अपि सिम्पल् पास्ट्, पास्ट् कण्टिन्यूस्, पास्ट् पर्फेक्ट् टेन्स्, तथा फ्यूचर्, एवं नवधा भवन्ति टेन्सेस्। प्रधानतया 3 कालाः, पुनः तत्र उपविभागाः भवन्ति, तथा अत्रापि टेन्सेस् मूड्स् इति भवन्ति। अतः 10 लकारेषु लकारः इति व्यवहारः, टेन्स् मूड् इत्यस्य लकारः इति व्यवहारः, लट्, लिट् इति। तानि रूपाणि वयम् अत्र प्राप्तुं शक्नुमः। किमर्थं वयं व्यवहारे तु 5 लकाराणां प्रयोगं कुर्मः, किन्तु साहित्ये ततोऽधिकलकाराणां प्रयोगः भवति। तेषाम् अध्ययनम् एतेषाम् अत्र एतस्य साधनस्य सहायेन वयं कर्तुं शक्नुमः। इदानीं वयम् एतत् साधनानि अत्र पश्यन्तु उपरि, साधनानि, कोशः, कार्पस्, प्रकाशनानि, अनुसारकं, सविश्लेषण ई-ग्रन्थाः, पुनः अन्यान्यः सन्ति, एतत् प्राथम्यं भजति। वयं साधनानि इत्यत्र पश्यामः चेत् अत्र पदविश्लेषिका, मार्फोलाजिकल् एनलैजर् इति साधनम्। एतस्य साधनस्य प्रदर्शनम् अधुना समाप्तं। तस्य प्रयोगः, अभ्यासः कर्तव्यः अस्माभिः। अधुना पदनिष्पादि विश्लेषिका समाप्ता। वयं वाक्यविश्लेषणं पश्यामः। साधनानि, अत्र बहूनि साधनानि सन्ति, एतेषां साधनानां प्रदर्शनं क्रमशः करोमि, यदि समयः लभ्यते करोमि। अत्र अनुसारकम् अस्ति, तो पदविश्लेषणम् अहं प्रदर्शितवती। इदानीं वाक्यविश्लेषणं पश्यामः। दशरथस्य एकम् अत्र पदम् उदाहरणरूपेण प्रदत्तमस्ति। वाक्यं किमस्ति? दशरथस्य पुत्रः रामः नगरे कोशात् हस्तेन ब्राह्मणाय धनं ददाति। वयं यदा पदस्य विश्लेषणं कृतवन्तः तदा लिङ्गवचन विभक्ति विश्लेषणं प्रदर्शयति, ततः रूपाणि प्रदर्शयति, ततः प्रातिपदिकम् आश्रित्य कोशप्रदर्शनं, सर्वं बहु 3-5 प्रदर्शनं करोति। अधुना अहं वाक्यं दत्तवती, तर्हि समर्पयामि, यन्त्राय समर्पयामि। यन्त्राय समर्पयामि चेत् यन्त्रम् एवं कारकाणि
कारकसम्बन्धपुरस्सरं वाक्यविश्लेषणं करोति। तत्र कः विशेषः पश्यन्तु। ददाति इति क्रियापदम् आश्रित्य वाक्यगतपदैः क्रियापदेन सह क्रियापदं कीदृशं सम्पन्नं कल्पयति इति प्रदर्शयति। तो ददाति, वयं ददाति इत्यस्य क्रियापदस्य कर्ता कः इति अत्र द्रष्टुं शक्नुमः। कर्ता रामः। अपरमेकं यदा अहं विवरणं करोमि तदा पश्यन्तु। क्रियापदस्य अत्र वर्णाधारेणापि वयं विश्लेषणं कर्तुं शक्नुमः। कलर् कोड् अपि अस्ति। क्रियापदं पाटलवर्णेन अस्ति, पुनः कर्तृपदं गाढनीलवर्णेन अस्ति, पुनः तस्य विशेषणम् अपि कर्तृपदस्य विशेषणमपि गाढनीलवर्णेन अस्ति। अत्र कर्मपदम् अस्तु, कलर् कोड् विषये अनन्तरं वदामि। ददाति इति क्रियापदं। क्रियापदं ददाति इत्यस्य कर्ता कः? रामः। रामः, रामस्य विशेषणं किं? पुत्रः। रामः पुत्रः। कस्य पुत्रः रामः? दशरथस्य। अत्र दशरथस्य षष्ठी विभक्ति अस्ति, षष्ठी सम्बन्धः। पिता पुत्र सम्बन्धः अस्ति, जन्यजनकभावः अस्ति। तदनन्तरं रामः, दशरथस्य पुत्रः रामः ददाति। किं ददाति? धनं ददाति। धनं किम् इत्युक्ते अत्र कर्म। तदनन्तरं रामः, दशरथस्य पुत्रः रामः धनं ब्राह्मणाय ददाति। ब्राह्मणाय अत्र दानक्रियाय अस्ति। तो ब्राह्मणाय इति सम्प्रदानं भवति। तो दशरथस्य पुत्रः रामः धनं ब्राह्मणाय ददाति। केन ददाति इत्युक्ते हस्तेन ददाति। हस्तेन करणम् इति कारकं भवति। दशरथस्य पुत्रः रामः धनं ब्राह्मणाय हस्तेन ददाति। तर्हि कस्मात् ददाति इति प्रश्नः। तत्र कोशात्, कोशागारात् ददाति। दशरथस्य पुत्रः रामः धनं ब्राह्मणाय हस्तेन कोशात् ददाति। तर्हि कुत्र ददाति? कस्मिन् प्रदेशे ददाति? नगरे। नगरे ददाति। नगरम् इति नगरे इति अधिकरणं भवति। सप्तमी विभक्तौ अस्ति, अतः अधिकरणम्। अधुना विश्लेषणं। दशरथस्य पुत्रः रामः धनं ब्राह्मणाय हस्तेन कोशात् नगरे ददाति इति। एवं डिस्कोर्स् ग्राफ् इति उच्यते। तत् चित्ररूपेणापि प्रदर्शयति, वाक्यविश्लेषणं प्रदर्शयति। तदनन्तरं जेनरेट् वाक्यविश्लेषणं कारकसम्बन्धान् एतत् प्रदर्शयति। अत्रैव वयं हिंदी अनुवादमपि करोति यन्त्रं। दशरथ का पुत्र राम नगर में कोष से हाथ से ब्राह्मण को धन देता है। कदाचित् अनुवादः शुद्धः स्यात्, कदाचित् अशुद्धः स्यात्। यथा मानवमस्तिष्कं पूर्णतया परिणतं तथा यन्त्रस्य कृतकधीः परिणता नास्ति इति अवगन्तव्यम्। अपि च अत्र वयं पदविश्लेषणमपि प्राप्तुं शक्नुमः। पश्यामः। अपि च अत्र पश्यन्तु। संस्कृत ओरिजिनल् इति मॉर्फ् एनालिसिस्, अत्र मॉर्फ् एनालिसिस् अपि करोति। इत्युक्ते पदविश्लेषणं। संस्कृत संदीड, मॉर्फ् एनालिसिस् प्रूव्ड, मॉर्फ् इन् कांटेक्स्ट, कारक रिलेशन्स्, पॉसिबल रिलेशन्स्, कलर कोड, हिंदी जनरेशन। एवं अत्र विकल्पाः सन्ति। वयम् एतान् विकल्पान् चित्वा अपि द्रष्टुं शक्नुमः। मॉर्फ् एनालिसिस् करोतु इत्यपि वयं वक्तुं शक्नुमः। अधुना पश्यामः किं करोति, दर्शयति इति। चित्वा वयम् अधुना पुनः सबमिट् कुर्मः। किं ददाति?
एकैकस्य पदस्य कारकसम्बन्धम् आश्रित्य अत्र वर्णः प्रतिपादितः। क्रियापदस्य नीलवर्णः अत्र नोट्स् इति दृश्यते अस्पष्टम्। अनन्तरं क्रियापदस्य कर्तृपदस्य गाढनीलवर्णः। षष्ठीसम्बन्धस्य तु किञ्चित् नीलवर्णः किन्तु गाढः नास्ति। कर्मपदस्य हरितवर्णः। सम्प्रदानस्यापि नीलवर्णः। हस्तेन इति करणस्यापि गाढनीलवर्णः। एवम् अन्येषामपि एवं वर्णाः कलर् कोड् अपि प्रदत्तः इति विशेषः। तो वाक्यविश्लेषणं वयम् अनुसारकम् अत्र अनुसारकम् अस्ति। इदानीं स्वेच्छया वयं यत्किमपि पदं स्वीकुर्मः। कुसुमकुमारी महोदय, कुसुमकुमारी महोदय, भवती एकं वाक्यं वदतु, सरलं वाक्यं वदतु। तस्य विश्लेषणं यन्त्रं करोति। कुसुमकुमारी महोदय। अन्यः कश्चित्? महोदय। वदतु। महोदय, वदतु। अहं पाठशालां गच्छामि। उत्तमं। भवत्याः नाम श्रीदेवी। श्रीदेवी। उत्तमम्, अहं ददामि। अहं पाकशालां गच्छामि। श्रीदेवी महोदय, भवती अधुना यन्त्रेण प्रदर्शितं कारकविश्लेषणं पठित्वा अ, बोधयतु। किं प्रदर्शयति? अहम् अहमिति कर्ता। हम्म। पाकशालां कर्म हम्म। गच्छामि इति कर्म। गच्छामि इति गच्छामि कर्म। हम्म, क्रिया। सरि, क्रिया। हम्म। क्षम्यताम्। क्रिया। पाकशाला। हम्म। पाकं कर्म। कर्म। उत्तमम्, हम्म, उत्तमम्। हम्म। अस्तु। गमनक्रियायां कर्ता अहं, कर्म पाकशाला। अस्तु। एतादृशं वयं स्वयमपि वाक्यानि दातुं शक्नुमः, यस्य विश्लेषणं यान्त्रिकविश्लेषणं प्रदर्शयति यन्त्रम्। अस्तु। एतस्य साधनस्य नाम अस्ति अनुसारकम्। अपरं वयं अर्थविश्लेषणं कर्तुं शक्नुमः खलु। अस्माकं मस्तिष्कम् अर्थं विश्लेषयति। कथं विश्लेषयति? वयं बाल्ये डिक्षनरीस्, कोशान् पठामः। अनन्तरं अस्माकं पाठ्यपुस्तके पदानि बोध्यन्ते। तद्गतचित्रमपि दृष्ट्वा वयम् अर्थम् अवगच्छामः, कोशान् पठामः। तर्हि अत्रापि यान्त्रिककोशाः भवन्ति, ई कोशाः इति अमरकोशः भवति। पुनः वयं बाल्यकाले क्रियापदानि अपि पठामः। अहं स्मरामि, गो, गोयिङ्ग्, वेण्ट्, गॉन् इति रूपाणि पठामः। तर्हि तथा शताधिकधातूनां सहस्राधिकक्रियापदानां रूपाणि पठामः। संस्कृतेपि तादृशकोशाः सन्ति। धातुकोशः अस्ति, अमरकोशः अस्ति, धनञ्जयकोशः अस्ति, धनञ्जयरूपनाममाला इति। तर्हि वैजयन्तीकोशः, प्रमुखः कोशः अमरकोशः, तथैव धातुपाठः। ई कोशः
अपि भवन्ति। अमरकोशः इतः पूर्वमेव प्रदर्शितः, तर्हि अत्र अमरकोशः पृथक्तया अपि वयं कोशं ज्ञातुं प्राप्तुं शक्नुमः। अत्र पूर्वमेव वयं सिंहः इति पदं दद्मः। सिंहः अत्र पर्यायवाचिशब्दान् पर्यायवाचिशब्दं पश्यामः। हरिः मृगराजः on the top. हाँ, तो पर्यायवाचिशब्दान् प्रदर्शयति यन्त्रं सिंहस्य। कुड नाट् फैंड सिंह। अत्र पश्यामः प्रातिपदिका इति अस्ति। अहं रूपं दत्तवती, प्रथमाविभक्तिरूपं। तर्हि प्रथमाविभक्तिरूपेण वयं पर्यायवाचिशब्दान् द्रष्टुं न शक्नुमः, प्रातिपदिकम् एव दातव्यं। सो सिंह इति प्रातिपदिकं यदा दत्तवती तदा यन्त्रं पर्यायवाचिशब्दान् प्रदर्शयति। सिंहस्य पर्यायवाचिशब्दाः सिंह, मृगेन्द्र, पञ्चास्या, हर्यक्ष, केसरिन्, हरि, कण्ठीरवा, मृगरिपु, मृगदृष्टि, मृगाशना, पुण्डरीका, पञ्चनका, चित्रकाया, मृगद्विषा इति। ह्यः अहं मृगपक्षिशास्त्रं प्रदर्शितवती, तदनुसारं एते जातिप्रभेदाः, लक्षणानि भिन्नानि। किञ्चित् एकः सिंहः मृगेन्द्रात् भिद्यते लक्षणभेदेन। अत्र यदा कर्सर् स्थापयामः किञ्चित् अधः टेक्स्ट् अपि दृश्यते, अक्षराणि, कानिचन पदानि दृश्यन्ते। इत्युक्ते अमरकोशगत मूलम् अपि दृश्यते, काण्ड, वर्ग, श्लोक, पाद सर्वमपि रेफरेन्स् इति वदामः खलु, उद्धरणमपि दृश्यते, कुतः स्वीकृतम् इति, लिङ्गवर्गः इति पुल्लिङ्गे। एवं विवरणमपि वयं द्रष्टुं शक्नुमः। अत्र पुनः कर्सर् स्थापयामः चेत् रूपाणि अपि दृश्यन्ते, पापप् विण्डो दृश्यते, ततः रूपाणि अपि दृश्यन्ते। एतस्य प्रयोगम् एवं कर्तुं शक्नुमः, अमरकोशस्य प्रयोगम्। एतान् सर्वान् अपि वयं, यदि विद्यालयशिक्षकाः सन्ति, कार्यशालाः रचयितुं शक्नुवन्ति, छात्रेभ्यः एतानि प्राजेक्ट् असैन्मेण्ट्स् रूपेण दातुं शक्नुवन्ति, बोधयितुं शक्नुवन्ति। अमरकोशस्य प्रदर्शनं, तदनन्तरं तर्हि धातुकोशस्य विवरणं पश्यामः। कान्कर्डेन्स् आफ् पाणिनीयन् धातुवृत्तिः अस्ति। अत्र कान्कर्डेन्स् धातुकोशः, धातुपाठः। धातुपाठे 2000 धातवः सन्ति इति वैयाकरणः जानन्ति, सामान्याः केचन जानीयुः। अत्र धातुपाठे प्रथमः धातुः अस्ति भू इति। धातुवृत्तिः तन्नाम व्याख्यानं, वृत्तिः इत्युक्ते व्याख्यानं, व्याख्या। तिस्रः व्याख्याः प्रसिद्धाः सन्ति। माधवीयधातुवृत्तिः, क्षीरतरङ्गिणी, धातुप्रदीपः। लिङ्क् अपि लभ्यते, वयम् उद्घाटयामश्चेत् भू इति धातोः अर्थः कः, सम्पूर्णं विवरणं लभ्यते। मूलधातुः भू इति, धातुः भू, अर्थः सत्तायाम् इति, टु बी इति, गणः भ्वादिः, पदी परस्मैपदी, अनन्तरं सेट् अनिट् इति विवरणमपि दृश्यते। माधवीयवृत्तिः, कामेण्ट्री, व्याख्यानं, सर्वं व्याख्यानं, विस्तृतं व्याख्यानम्। एतत् सर्वम् अध्येतुं जीवनकालः अपर्याप्तः। तदनन्तरं क्षीरतरङ्गिणी व्याख्यानम्, अधोभागे क्षीरतरङ्गिणी, तर्वात धातुप्रदीपवृत्तिः। इदानीं किञ्चित् अधोभागे पश्यामश्चेत् एतस्य रूपाणि अपि लक्ष्यन्ते। कर्तरि, लट् लकारे, लिट् लकारे, लुट्, लृट्, लोट्, लङ्, विधिलिङ्ग्, आशीर्लिङ्ग्, लुङ्, लुङ् इति। पुनः कर्मणि अपि पासिव् वाय्स् रूपाणि अपि दृश्यन्ते, प्रदर्शयति यन्त्रं। लट्, दशलकारेषु रूपाणि। अपि च एकस्मात् धातोः कृदन्तरूपाणि अपि निष्पाद्यन्ते। तर्हि कति कृदन्तरूपाणि निष्पाद्यन्ते। इदानीं वयं भवनम् इति वदामः, भावः इति वदामः, भावना इति वदामः,
तर्हि तादृशानि सर्वाणि कृदन्तरूपाणि अत्र ग्राफ् रूपेण दृश्यते। वयम् एतस्य अहं प्रदर्शयामि। शो फुल् सैज् इति अस्ति खलु, अत्र क्लिक् कुर्मः चेत् पश्यन्तु, मूलधातुः अत्र अस्ति भू इति। भू इति धातोः कति कृदन्तरूपाणि अत्र लभ्यन्ते? अद्भुत, अधिभू, अधिभूत, अन्तर्भाव, अवश्यं भाविन्, आविर्भाव, पुनः अत्र अनुभाव, अन्तर्भव, अन्तर्भू, अवश्यं भू, आविर्भू, उद्भव, उद्भाव, आशितभू, उद्भूत, उद्भूति, उद्भू, अ, समुद्भव, एकीभाव, द्वैधीभाव, फलितं भविष्णु, विभूत, प्रभूत, प्रभूति, प्रियं भविष्णु, प्रियं भावुक, बुभूषु, भवत्, भवन, भवन्त, भवन्ति, भवन्ति, भवितव्य, भवितृ, भविल, भविष्णु, भविष्यत्, भविष्य, भावक, भावन, भावना, शुभं भावुक, संभावना, संभावना, संभावित, भावित्र, भाविनी, भाविन्, भाव्य, भुवन्यु, भुविस्, भूति, भू, भूमत्, भूमय, भूरि, भूर्ज, भूर्ज, भूर्णि, विभव, विभाव, भूः, संभव, संभूति। एकस्मात् धातोः एतावन्ति कृदन्तरूपाणि निष्पाद्यन्ते। तर्हि कति प्रत्ययाः, कृत् प्रत्ययाः प्रयुज्यन्ते इत्यपि अत्र ज्ञातुं शक्यते। उदाहरणतया अद्भुत इत्यत्र अद् भू डुतच् इति प्रत्ययः, पुनः अधिभू इत्यत्र क्विप् प्रत्ययः, अधिभूत इत्यत्र क्त। एतस्य एकस्य एव अध्ययनम् एकं दिनं भवति। अत्र संक्षेपेण अलं विस्तरेण प्रदर्शनम् एकस्य पदस्य विवरणं दत्तवती। किं पदं, किं कृदन्तपदमस्ति, तत्र धातुः किम्, अनन्तरम् उपसर्गः कः, प्रत्ययः कः इति एकस्य पदस्य विवरणं दत्तवती। अपि च तो भू इति धातोः विवरणं, केवलम् एकस्य भूधातोः विवरणं, तथा द्विसहस्रधातूनां विवरणं करणीयम्। समयाभावात् एकैकस्य धातोः प्रदर्शनं न करोमि, अहं केवलम् एकस्य कृतवती। पश्यन्तु, तर्हि तथा एध् धातोः द्विसहस्रं धातुः, एवम् अत्र स्क्रोल् डौन् कुर्मः चेत् द्विसहस्रधातूनामपि सूचीं द्रष्टुं शक्नुमः। सावकाशं स्वयम् एतस्य प्रयोगं कर्तुं शक्नुवन्ति। यदि अपेक्षते केवलं संस्कृत कॉम्पिटिशन लिंग्विस्टिक टूल्स विषये वयं कार्यशालां रचयितुं शक्नुमः। 10 दिनात्मिकां कार्यशालां रचयितुं शक्नुमः। एवम् आन्लैन् एव भवितुम् अर्हति। एकैकस्य साधनस्य प्रदर्शनं, प्रयोगम्, अभ्यासं च कर्तुं शक्नुमः। आवश्यकतानुसारं पश्यामः। अस्तु, इदानीं धातुपाठस्य अनन्तरं पुनः संसाधनीं पश्यामः। कोशान् वयं दृष्टवन्तः। अमरकोशः धातुपाठः, वृत्तिः कथं भवति, रूपाणि कथं भवन्ति, तस्य एकस्मात् धातोः कति धा कृदन्तरूपाणि निष्पद्यन्ते, वयम् अल्पेनैव कालेन अक्षिसात् कर्तुं शक्नुमः। अस्माकं दृष्टिगोचरं भवति। यथा कृष्णः यशोदायाः समक्षं मुखमुद्घाट्य 14 भुवनानि प्रदर्शितवान्, तथा वयं केवलं कंप्यूटर् वन क्लिक् आधारेण सम्पूर्णम् एकस्य धातोः पूर्णं रूपं द्रष्टुं शक्नुमः, विश्वरूपं द्रष्टुं शक्नुमः, व्याकरणस्य विश्वरूपं द्रष्टुं शक्नुमः। कोशानां प्रदर्शनं जातं, साधनेषु एकं साधनं दर्शितते, अनुसारकं वाक्यविश्लेषकम् अपि दर्शितवती। अपरं ई ग्रन्थान् प्रदर्शयामि। अस्माकं हस्ते पुस्तकानि भवन्ति, ग्रन्थालये पुस्तकानि भवन्ति, गृहे पुस्तकानि भवन्ति, व्यक्तिगत ग्रन्थालयेषु पुस्तकानि भवन्ति। पुस्तकम् आदाय वयं पठामः,
तदनन्तरं किं भवति तर्हि यन्त्र इदानीं PDF रूपेणापि ग्रन्थाः सन्ति एक कोशप्रदर्शनं जातं वाक्यप्रदर्शकम् अपि अभवत् इदानीं अ, वयं PDF रूपेणापि ग्रन्थानाम् अध्ययनं कुर्मः ग्रन्थान् प्राप्य अध्ययनं कुर्मः तर्हि ई ग्रन्थाः अपि रच्यन्ते अधुना केचन उपलभ्यन्ते संक्षेपरामायणं तस्यापि नूतन आविष्कृतिः अस्ति भगवद्गीता पुरातनप्रतिः अस्ति नूतनप्रतिः अस्ति शिशुपालवधम् इति महाकाव्यं रघुवंशस्यापि रघुवंशमहाकाव्यस्यापि ई वर्षन् अस्ति ई ग्रन्थः अनन्तरं सहस्रवाक्यानाम् अपि अत्र विवरणं भवति पश्यामः संक्षेपरामायणम् इत्यस्य ई ग्रन्थः तस्य स्वरूपं पश्यामः पदविभागं प्रदर्शयति अन्वयं पदपरिचयं कारकसम्बन्धः सन्धिविच्छेदः यन्त्रे पदविभागार्थं सन्धिविच्छेदः सन्धिविच्छेदार्थम् अत्र एकं साधनमस्ति अन्वयं तद् सेण्टेन्शियल् अनालिसिस् अनुसारकमिति दृष्टवन्तः सो तदपि साधनम् आविष्कृतं मार्फोलाजिकल् एनलैजर् पदविश्लेषिका अपि अस्ति कारकसम्बन्धान् अपि इतः पूर्वं वयं दृष्टवन्तः सन्धिविच्छेदम् भिन्न भिन्न यन्त्राणि सन्ति सम्भूय ई ग्रन्थमपि वयं द्रष्टुं शक्नुमः तैः साधनैः ई ग्रन्थः रचितः तर्हि अत्र पश्यन्तु अत्र ई रीडर् इति नुदामः चेत् शतं संक्षेपरामायणे 100 श्लोकाः सन्ति अत्र 10 श्लोकानाम् एकः गणः रचितः प्रथमगणं चिनुमः चेत् पुनः अत्र 10 श्लोकानां प्रदर्शनं भवति प्रथमश्लोकं पश्यामः तर्हि अत्रापि कलर् कोड् वर्णः एकैकस्य पदस्य कृते एकः वर्णः प्रदत्तः प्रथमं पश्यामः तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम् पूर्णश्लोकः श्लोकसङ्ख्या सेलेक्ट् तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् एकैकस्य पदस्य पदविश्लेषणं प्रदर्शयति तपस्वाध्यायनिरतं पुल्लिङ्गः द्वितीयविभक्तिः एकवचनम् अत्र निरत इति शब्दे नि रम् इति तप्रत्ययान्तं द्वादिगणः तदनन्तरं तपस्विन् इति प्रातिपदिकं पुल्लिङ्गः प्रथमाविभक्ति एकवचनं वाग्विदां वाच् इति प्रातिपदिकं पूर्वपदम् उत्तरपदं विद् अत्र पुल्लिङ्ग विश्लेषणमस्ति पुल्लिङ्गं षष्ठी विभक्तिः बहुवचनमिति वरं पुल्लिङ्गं द्वितीयाविभक्ति एकवचनं ततः नारदम् इति पुल्लिङ्गं द्वितीयाविभक्ति एकवचनं परिपप्रच्छ इति क्रियापदं लिट् लकारः तर्हि परि इति उपसर्ग प्रच्छ इति धातुः कर्तरि लिट् प्रथमविभक्ति एकवचनं परस्मैपदी तुदादिगणः वाल्मीकिः वाल्मीकि इति प्रातिपदिकं पुल्लिङ्ग प्रथमविभक्ति एकवचनं मुनिपुङ्गवम् अत्र समस्तपदमस्ति मुनि इति पूर्वपदं पुङ्गवम् इति उत्तरपदं पुल्लिङ्ग द्वितीयविभक्ति एकवचनम् अत्र पश्यामः डिस्कोर्स् ग्राफ् इति अस्ति एतस्य वयं प्रदर्शनं कुर्मः तर्हि सम्पूर्णस्य श्लोकस्य कारकसम्बन्धान् प्रदर्शयति परिप्रप्रच्छ यत् गाढ पाटलवर्णे अस्ति तत्तु क्रियापदमिति तर्हि परिप्रप्रच्छ इति क्रियापदस्य कर्ता कः वाल्मीकिः तस्य विशेषणं तपस्वी इति
एतस्य क्रियापदस्य कर्मपदं नारदं, नारदस्य विशेषणं वरम् इति। पुनः तत्र वाग्विदां वरं तन्निर्धारणषष्ठी अस्ति, वाग्विदां। क्षम्यतां महोदय, आम् महोदय वदतु। क्षम्यताम्। आम् आम्, अहमपि मम लेप्टाप् उपरि पश्यन्ती अस्मि, किन्तु हम्म, भवती यद् दर्शयन्ती अस्ति खलु तद् अस्माकं लेप्टाप् मध्ये न दृश्यते। तद् भिन्नम् अस्ति, नाम अस्ति बहु समीचीनरीत्या तत्र लिखितमस्ति, हम्म। किन्तु यथा भवती अत्र चार्ट् रूपेण दर्शयन्ती अस्ति खलु तथा न दृश्यते अत्र। तत् हा, कुत्र गतवती भवती, कृपया पश्यतु, वदतु। अहं पुनः प्रदर्शयामि। ई रीडर्, ई रीडर् पुनः 1 to 10 श्लोकास्। तत्र प्रथमः श्लोकः। अत्र श्लोकं दृश्यते, श्लोकस्य विश्लेषणमपि दृश्यते, पदविश्लेषणं दृश्यते। क्षम्यतां, तत्र ई रीडर् वयं द्रष्टुं न शक्नुमः। कथं? अन्तः प्रवेशाय अत्र नुद्यताम् इति दृष्टं तत्, हा हा, पुनः दर्शयामि, किन्तु पुनः आम् दर्शयामि। एतत् खलु भवती होम् पेज् एतदेव खलु पश्यति? होम् पेज् एतदेव खलु दृश्यते भवत्याः यन्त्रे? आमाम्, एतद् दृश्यते, किन्तु ई अस्माकं रीडर्, स्क्रीन् उपरि आगच्छति अन्तः प्रवेशाय अत्र नुद्यताम्, हा, ई रीडर् न आगच्छति। अत्र उपरि ई रीडर् इति नास्ति वा? नास्ति खलु महोदय, तत्र स्क्रीन् उपरि न, अस्तु, कुत्रापि नास्ति। प्रथमं तावत् हा भवती पश्यतु। हा कक्षायाः हा, अन्ते किञ्चित् समयं ददामि, भवती मम आमाम् सूचनाः अनुसृत्य प्रयोगं करोतु। आमाम्, अत्र ई धन्यवादः। रीडर्स्, ई ग्रन्थाः इति के के ग्रन्थाः इति दर्श्यन्ते। अहं न्यू वर्षन् स्वीकृतवती, न्यू वर्षन्, तत्र ओल्ड् वर्षन् न्यू वर्षन् अस्ति, अतः न्यू वर्षन् स्वीकरोमि। अत्र ई रीडर् इति यत्र अस्ति तत्र पश्यामः श्लोकाः। पुनः प्रथमश्लोकः अत्र प्रदर्शितं, प्रथमश्लोकः प्रदर्शितः। सम्पूर्णं विवरणं, वाक्यगत पदविश्लेषणम् अस्ति। अर्थः अपि हिन्दीभाषया विवृतमस्ति। अत्र ग्राफ् यद् दृश्यते, चित्रं यद् दृश्यते, तस्य उपरि क्लिक् कुर्मः चेत् केवलं ग्राफ् एव दृश्यते। कंप्यूटर् यन्त्रपटले केवलं ग्राफ् दृश्यते। अस्तु, एवं सर्वानपि वयं श्लोकान् द्रष्टुं शक्नुमः। अहं केवलं रामायणं प्रदर्शितवती, तथा भगवद्गीतामपि किञ्चित् कथम् उद्घाटनीयम् इति दर्शयामि। भगवद्गीता न्यू वर्षन्। यदा अहं प्रदर्शयामि तदैव भवन्तः प्रयोगं कर्तुं प्रयत्नं मा कुर्वन्तु। तेन किं भवति इत्युक्ते, कदाचित् यान्त्रिकलोपकारणेन अनुक्षणं प्राप्तुं न शक्नुमः। ओल्ड् वर्षन् एव प्रदर्शयामि, पश्यन्तु। प्रथमत्र एतदस्ति मुखपुटम्। 18 अध्यायाः अपि अत्र प्रदर्श्यन्ते। प्रथमाध्याये पुनः क्रमशः सर्वे श्लोकाः अत्र प्रदर्श्यन्ते। अहं प्रथमं श्लोकं पश्यामि। प्रथमं श्लोकम् अहं तस्य उपरि क्लिक् करोमि चेत् पदस्य विश्लेषणं दृश्यते। पदमस्ति, पदस्य विश्लेषणमस्ति, पदस्य पदार्थः अस्ति, आङ्ग्लभाषया हिन्दीभाषया अपि अस्ति। कलर् कोड् पश्यन्तु। एकैक कलर् एकैक विभक्तिं सूचयति। गाढ पाटलवर्णः क्रियापदमिति, अव्ययं किञ्चित् लैट् पिङ्क् कलर् इति। एवम् अन्य क्रियापदं सर्वदा कर्तृपदं गाढनीलवर्णेन भवति। अन्यवर्णः कर्मपदाय हरितवर्णः। अधिकरणं तत् नाम सप्तमी विभक्तये एकः वर्णः। वर्णाधारेण वयं विभक्ति विश्लेषणं द्रष्टुं शक्नुमः। अत्र कारकसम्बन्धविश्लेषणमपि, वाक्यविश्लेषणं, कारकसम्बन्धविश्लेषणमपि दृष्टिगोचरं कर्तुं शक्नुमः। अकुर्वत, धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः, मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय इति खलु श्लोकः। तर्हि अकुर्वत इति क्रियापदं, तस्य के कारकसम्बन्धाः सन्ति पश्यामः।
अकुर्वत कर्ता तर्हि मामकाः पाण्डवाः कीदृशाः युत्सवः धर्मक्षेत्रे कुत्र धर्मक्षेत्रे समवेताः तत्र सञ्जय इति सम्बोधनं कुत्र कुरुक्षेत्रे धर्मक्षेत्रे अधिकरणमस्ति च एव किम् इति एवं कारकविश्लेषणं पूर्णतया प्रदर्शयति सर्वेषां श्लोकानां वयम् एतादृशं विश्लेषणं द्रष्टुं शक्नुमः न केवल अत्र भगवद्गीतायाः सम्पूर्णायाः विश्लेषणम् ई ग्रन्थः आविष्कृतः तथा तथा एकैकः संस्कृतज्ञः एकैकं काव्यम् आश्रित्य एतादृश ई ग्रन्थम् आविष्कर्तुं शक्नोति एतेषां ग्रन्थानां निर्माणे छात्राणां शोधछात्राणां योगदानमेव महत्त्वपूर्णमस्ति इति विशेषः अहं तदपि अन्ते वदामि समयाभावः वर्तते समयः अवसितः तथापि प्रयतिष्ये भगवद्गीतायाः प्रदर्शनम् ओल्ड् वर्षन् द्रष्टुं शक्नुमः अधुना न्यू वर्षन् तु अधुना न जायते पुनरेकवारं प्रयतिष्ये अस्तु समयाभावः शिशुपालवधं दर्शयामि शिशुपालवधे केवलं 10 सर्गमित काव्यमेव निर्मितम् अधुनापि एतत् हस्तगतं नास्ति कदाचित् काचित् समस्या भवति रघुवंश निर्माणेपि छात्राणां योगदानमेव अस्ति एतदपि बहुकालम् अस्तु अन्यस्मिन् सन्दर्भे अहं प्रदर्शयामि ई ग्रन्थाः एते रचिताः इदानीं साधनानां विषये किञ्चित् शीघ्रतया प्रदर्शयामि नौन् जेण्डर् इति नामपदनिष्पादिका नौन् जनरेटर् वयम् एकं पदं स्वीकुर्मः राम इति तर्हि नामपदं पुल्लिङ्गं रूपाणि प्रदर्शयतु इति यन्त्रमादिशामश्चेत् सप्तविभक्तिषु रूपाणि त्रिषु वचनेषु रूपाणि प्रदर्शयति पूर्वमपि प्रदर्शितवती राम इति प्रातिपदिकं तत्र कर्सर् स्थापयित्वा नुदामः चेत् अमरकोश मोनियर् विलियम्स् आप्टे इत्यादि पञ्चकोशाः प्रदर्श्यन्ते पुनः अत्र रामः इति रूपं वयं स्पृशामश्चेत् कर्सर् साधनेन स्पृशामश्चेत् ततः रूपसिद्धिं द्रष्टुं शक्नुमः तर्हि नामवाचकरूपाणां निष्पादनम् एतेन नौन् जनरेटर् अथवा नामरूपनिष्पादिकया कर्तुं शक्नुमः पुनः क्रियारूपनिष्पादिका अत्र धातुपाठः भवति धातुपाठः धातुपाठविषये क्रियारूपनिष्पादिकाविषये अनन्तरं प्रदर्शयामि गुण इति शब्दं अधुना एतदपि न प्रवर्तते म्यूट् कुर्वन्तु अहं पुनरेकवारं प्रयतिष्ये यन्त्रे कदाचित् अवरोधः जायते
भरद्वाज एकवारम् आगच्छतु। अस्माकम् एतत् कुत्र अस्ति? स्टक् भवति, तत् म्यूट् करोतु। ओके, प्रथमं दर्शयन्तु। धातु क्रियारूपनिष्पादिका इति साधने उपसर्गः इति विभागः, धातुः, प्रयोगः, पदी, णिजन्तम् इति विभागाः सन्ति। उपसर्गाणां सूची अत्र अस्ति। वयं 22 उपसर्गान् जानीमः। तदनन्तरं 200 धातवः इति महिला प्रदर्शितवती। सः धातुपाठः अपि अत्र दृश्यते। स्क्रोल् डौन् कुर्मः चेत् सर्वे धातवः अत्र वर्णक्रमरूपेण प्रदर्श्यन्ते। अत्र कर्तरि प्रयोगः, कर्तरि कर्मणि भावे प्रयोगः, पदि परस्मैपदी आत्मनेपदी उभयपदी इति। अत्र निजन्तम् अपेक्षते चेत् अत्र नुत्वा चित्वा वयं प्राप्तुं शक्नुमः रूपाणि। पुनः देवनागरी इन्पुट् एन्कोडिङ्ग् देवनागरी विकल्पाः सन्ति। देवनागरी WX रोमन् IAST इति। यदि अस्माकं यन्त्रे देवनागरी नास्ति तर्हि WX नोटेशन् इति स्वीकर्तुं शक्नुमः। औट्पुट् एन्कोडिङ्ग् सर्वदा देवनागरी रोमन् अपि अस्ति। अस्तु, इदानीम् अहम् उपसर्गरहित धातुपदमेव चिनोमि। अस्माकं प्रसिद्धं धातु गम् इति खलु, तर्हि गम्। अत्र उट्टङ्कनेन अहं गम् धातुं प्राप्तुं शक्नोमि। कर्तरि प्रयोगम् एव ज्ञातुम् इच्छामि। परस्मैपदी धातुः एव। तर्हि रूपाणि प्रदर्शयतु इति यन्त्रम् आदिशां चेत् दशलकारेषु रूपाणि अत्र दृश्यन्ते। अहं कर्मणि प्रयोगे रूपाणि ज्ञातुम् इच्छामि, तर्हि कर्मणि इति विकल्पं चित्वा रूपाणि प्रदर्शयतु इति कथयामि। तर्हि अत्र आत्मनेपदीरूपाणि इव भवन्ति। कर्मणि गम्यते सर्वाणि रूपाणि प्राप्तुं शक्नोमि। तर्हि निजन्तम् अधुना नोपलभ्यते, अग्रे कार्यं प्रचलति। अहं सोपसर्गधातुं प्राप्तुम् इच्छामि। तर्हि आङ् आगच्छति इति सुपसर्गं सोपसर्गधातुं रूपाणि ज्ञातुम् इच्छामि। तर्हि परस्मैपदी स्वीकरोमि। आङ् कर्मणि नास्ति, अत्र प्रयोगं कर्तरिप्रयोगं परस्मैपदी, परस्मैपदी इति चित्वा रूपाणि प्रदर्शयतु इति यन्त्रमादिशां चेत् सोपसर्गधातु धातोः क्रियारूपाणि क्रियापदानि। अतः एवं सर्वाणि धातुरूपाणि प्रयुज्य अहं रूपाणि निष्पादयितुं शक्नोमि। सो क्रियारूपनिष्पादिका, कृदन्तरूपनिष्पादिका अपि पुनः गम् इति धातुमेव चित्वा कृदन्त प्रातिपदिकरूपाणि प्राप्तुं शक्नोमि। तृच् प्रत्ययः, तव्यत्, शत्रु, शानच्, लट् कर्तरि लट् कर्मणि, घै प्रत्ययः, णुल्, ण्यत्, ल्युट्, यत्, तवतु, अनीयत्। शताधिक कृत् प्रत्ययाः सन्ति। तेषु वयम् अत्र अङ्गुलिगणनीयाः प्रत्ययाः एव अत्र कल्पिताः। तुमुन्, नमुल्, त्वा इति कृत् अव्ययानि अपि अत्र सन्ति। तर्हि गन्तृ, गन्त्री प्रातिपदिकरूपाणि अत्र भवन्ति एव। गन्तुं, गामं, गत्वा इति एतानि सर्वाणि प्रातिपदिकानि। अतः रूपाणि कथं ज्ञातव्यानि? किमपि वयं गत इति शब्दं स्वीकृत्य पश्यामः चेत् रूपाणि प्रदर्शयति। सप्तविभक्तिषु 3 वचनेषु अपि रूपाणि प्रदर्शयति। अस्तु, इत्थं वयम् एतस्य कृदन्तरूपस्य प्रयोगं दृष्टवन्तः। तद्धितरूपनिष्पादिका कार्यं करोति चेत् प्रदर्शयामि। यथा एकस्मात् नामपदात् अन्यनामपदस्य निर्माणम्। इतोपि अधुना क्रियाशीलं नास्ति। अस्तु, वयम् अन्यत् पश्यामः। सन्धि, सन्धिविच्छेदिका।
एतद्द्वयमपि बहु प्राथम्यं भवति। अहं राम प्लस् राम अनन्तरम् आलयः इति पदद्वयं ददामि। तर्हि प्रथमं पदं राम, द्वितीयं पदम् आलयः, संहितपदं रामालयः, पररूपसन्धिः इति सूत्रमपि प्रदर्शयति ऊमाङ्गुश्च। अहं सूत्रेण अर्थं न अवगच्छामि, तर्हि अर्थं कथं ज्ञातुं शक्नोमि? अत्र कोशः अपि अस्ति। व्याकरणग्रन्थस्यापि लिङ्क् अस्ति। काशिका, न्यासः, पदमञ्जरी, सिद्धान्तकौमुदी, बालमनोरमा, तत्त्वबोधिनी, लघुसिद्धान्तकौमुदी, पूर्ण व्याकरणग्रन्थजातमत्र उपलभ्यते इति विशेषः। सुधाटीका, सरलाटीका, प्रौढमनोरमा, लघुशब्देन्दुशेखरः, महाभाष्यम्। अहं यस्य कस्यापि ग्रन्थस्य विवरणं प्राप्तुं शक्नोमि। तो एकैकस्य सूत्रस्य पदविच्छेदम्, अनुवृत्तिम्, अधिकारम्, अनुवृत्तिसंहितं सहितं सूत्रं, तस्य विवरणम्, आङ्ग्लभाषया विवरणम्, अहं त्रिषु अथवा चतुर्षु भाषासु अपि विवरणं ज्ञातुं शक्नोमि। लोके यावन्तः व्याकरणग्रन्थाः सन्ति तावतां ग्रन्थानाम् अवलोकनम् इतः प्राप्तुं शक्नोमि, पठितुं शक्नोमि। इत्थं वयं व्याकरणग्रन्थान् अपि अवलोकयितुं शक्नुमः। सन्धि, अत्र सन्धिं कृत्वा सूत्रमपि दृष्ट्वा सूत्रविवरणमपि साक्षात् व्याकरणग्रन्थात् द्रष्टुं शक्नुमः। रामालयः इति इतः पूर्वम् अहं पदद्वयं दत्तवती, इदानीम् एकं पदं दत्त्वा पश्यामि चेत् राम आलयः, आलयः इति दर्शयति। इतोपि क्लिक् हियर् टु सी आल् पासिबल् सोल्यूशन्स् इति वदति, तर्हि तद् एतादृशं विश्लेषणं ददाति। संस्कृते पदविच्छेदः बहुधा भवितुमर्हति। तत्र श्लेषः एव कारणं भवति, सभङ्गश्लेषः। रामालयः इति रामपदं, पूर्वपदं राम भवितुमर्हति, रामा भवितुमर्हति, ततः उत्तरपदं लयः भवति, अलयः भवितुमर्हति, आलयः, अलयः, आलयः, अलयः, आलये, भिन्न विच्छेदाः भवन्ति। किमर्थम् एवम् इत्युक्ते अहं पूर्वमेव उक्तवती, रामशब्द, राम इति पदं रूपं शब्दरूपमपि भवितुमर्हति, धातुरूपमपि भवितुमर्हति। अत्र पश्यन्तु, गाढपाटलवर्णे अस्य तद् क्रियापदमपि अस्ति इति दर्शयति। अतः भिन्न विश्लेषणानि दृश्यन्ते, पदच्छेदाः दृश्यन्ते। एतादृशविच्छेदाः यदा वयं श्लेषकाव्यं पठामः तदा उपयोक्तुं शक्नुमः, एतस्य प्रयोगः। तो पदविश्लेषिका, सन्धि, सन्धिविच्छेदिका, इतोपि अन्यप्रक्रिया लिपिपरिवर्तनिका इति। ये शोधछात्राः सन्ति ते शोधपत्रे संस्कृतश्लोकानाम् उद्धरणं कुर्वन्ति, तदा डायक्रिटिकल् मार्क्स् रामः वनं गच्छति इति वाक्यं डायक्रिटिकल् मार्क्स् दत्वा, एतद् रोमन् देवनागर्याम् अस्ति, अहं वित् डायक्रिटिकल् मार्क्स् टेक्स्ट् दातुम् इच्छामि, मम पत्रे निक्षेप्तुम् इच्छामि, तर्हि ट्रान्स्लिटरेट् इति साधनम्, एतत् लिपिपरिवर्तनिका इति साधनं। तेन साधनेन अहं लिपिं परिवर्त्य मम शोधपत्रे वित् डायक्रिटिकल् मार्क्स् वाक्यानि वा श्लोकान् वा प्रदर्शयितुं शक्नोमि। एवं रामः अत्र कापि पेस्ट् करोमि, तथा एतानि सर्वाणि अपि नित्योपयोगीनि साधनानि, अध्ययनाय वा अनुसन्धानाय वा उपयोक्तुं शक्नुमः। साधनानि बहूनि अहं प्रदर्शितवती, कोशद्वयं, अनुसारकम्, ई-रीडर्स् इति। अपरमेकम् अस्ति अत्र डिजिटल रिसोर्सेस्, टैगिंग गाइडलाइन्स, टैग्ड कार्पोरा, गवेषिका इति प्रकाशनानि, रिसर्च आर्टिकल्स्, स्टूडेंट्स् थीसिस्, 20 शोधछात्राः एतस्मिन् आविष्करणे कार्यं कृतवन्तः। एकैकं PhD थीसिस् एकैकस्य साधनस्य आविष्काराय कल्पता इति विशेषः। एतत् सर्वं कर्तुं नियमाः रचिताः, यथा व्याकरणनियमाः भवन्ति, सूत्राणि भवन्ति, तथा अत्र केन प्रकारेण यन्त्रम् आविष्कुर्यात्,
कथं यन्त्रं विश्लेषणं प्रदर्शयेत् केन क्रमेण प्रदर्शयेत् इति ट्यागिङ्ग् गैड्लैन्स् भवन्ति भवन्तः द्रष्टुं शक्नुवन्ति मार्फ् एनलैजर् कथं प्रवर्तेत पार्ट्स् आफ् स्पीच् गैड्लैन्स् कथं भवन्ति सन्धि स्प्लिट्टिङ्ग् गैड्लैन्स् समास ट्यागिङ्ग् गैड्लैन्स् कारकविषये पश्यन्तु विस्तृतम् अध्ययनं यान्त्रिकदृष्ट्या यन्त्रं केन रूपेण एतेषाम् अध्ययनं कुर्यात् एतस्य विश्लेषणं कुर्यात् प्रदर्शयेत् तत् क्रमम् अपि तस्य विषये गैड्लैन्स् भवन्ति एतत् सर्वं पठितुं महान् कालः अपेक्षते एतत् सर्वं प्रदर्श्य कर्तुं दीर्घकालिकसत्रम् अपेक्षते एतदपि विषयः अस्ति कार्पस् एतद् सर्वमपि नियमजातम् अनुसृत्य अस्माकं छात्राः कार्यं कृतवन्तः यन्त्रं पूर्वं छात्राः अधीत्य एतान् नियमान् अधीत्य छात्राः यन्त्रं पाठयन्ति स्म एतदर्थं 4 वर्षात्मककालः अपेक्षितः आसीत् अधिकतया एतानि साधनानि एकस्मिन् प्रकल्पस्य अङ्गभूतेन निर्मितानि सः प्रकल्पः अस्ति प्रोजेक्ट्स् दर्शयामि पब्लिश् पेपर्स् अवैलबल् Sanskrit competition development of Sanskrit competition linguistic tools and Sanskrit Hindi machine translation इत्यस्मिन् प्रकल्पे एतानि आविष्कृतानि एतस्य संसाधनी इति पटलस्य निर्मात्री अस्ति अम्बा कुलकर्णी महोदया HCU हैदराबाद सेंट्रल यूनिवर्सिटी इत्यस्मिन् संस्कृतविभागः अस्ति तस्य विभागस्य अध्यक्षः एतस्याः आध्वर्यवे बहवः संस्कृतछात्राः कार्यं कृतवन्तः शोधछात्राः तेषु छात्रेषु अहमपि अन्यतमा आसम् छात्राः कार्यं कृतवन्तः मादृशाः आचार्याः अपि कार्यं कृतवन्तः तेषु अहमपि अन्यतमा अस्मि अत्र कुत्रचित् तस्य विवरणमपि दृश्यते प्रोजेक्ट् डिपार्ट्मेंट डिपार्ट्मेंट ऑफ इंफॉर्मेशन टेक्नोलॉजी भारतसर्वकारस्य एकः विभागः अस्ति तेन अनुदानं दत्तं तेन अनुदानेन एतानि सर्वाणि न कानिचन अत्यधिकानि साधनानि निर्मितानि निर्माणे के नियमाः प्रतिपादिताः के एतान् नियमान् प्रतिपादितवन्तः के विद्वांसः नैयायिकाः योगदानं कृतवन्तः संस्कृतसङ्गणकज्ञाः योगदानं कृतवन्तः सुसाहितिकाः अपि योगदानं कृतवन्तः अनन्तरं आयुर्वेदज्ञाः भिन्नभिन्नशास्त्रज्ञाः अपि योगदानं कृतवन्तः मीमांसकाः नैयायिकाः वयम् अत्र टूल्स् द्रष्टुं शक्नुमः न्यायचित्रदीपिका इति आलङ्कारिकाः यमकानुप्रास टूल् अपि अस्ति बहु दीर्घं सत्रं भविष्यति अलं विस्तरेण डेवलपर्स् इति एकं भवति तद् दर्शयितुम् इच्छामि स्म अत्र पत्राणि शोधपत्राणि अत्र वयं प्राप्तुं शक्नुमः पठितुं शक्नुमः प्रोजेक्ट्स् के सन्ति इति एतद् एकं वेब्सैट् अस्ति इतोपि वेब्सैट् संस्कृत हेरिटेज सैट् अपि अस्ति संस्कृत लाइब्रेरी इति अपरमपि वेब्सैट् अस्ति तान् परिशील्य वयं प्रयोक्तुं शक्नुमः अत्र अहम् इदानीं यद्यत् प्रदर्शितवती तस्य पीपीटी रूपमपि लभ्यते विवरणमपि भवति निर्माणे एतद् पूर्णस्य एतस्य रिकर्षन् इन् द संस्कृत वर्ड जनरेशन प्रोसेस् का प्रक्रिया अनुसृता कीदृशी प्रक्रिया अनुसृता इति एतदपि द्रष्टुं शक्नुमः अस्तु इदानीम् एकेपि प्रश्नाः सन्ति तर्हि प्रष्टुमर्हन्ति अहं तदर्थम् अवसरं कल्पयामि प्रायः इदानीं प्रष्टुमर्हन्ति सन्देहनिवारणं कर्तुं शक्नुवन्ति
काचित् द्रष्टुमिच्छति खलु स्वयन्त्रे द्रष्टुमिच्छति तदर्थमपि समयं कल्पयामि स्टाप्